अभि तस्मात् विराट विराजो अधिपुरुषः स्वजातो अत्यरिच्यत अस्यात् भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञवदन्तता वसन्तो अस्या सीताज्ञम् ग्रीष्म यद्वर्षरत्तविः सप्तास्याशङ्करयः त्रिसप्तः समिधः कृताः देवायज्ञं तन्वाराः अवज्ञं पुरुषं वसुं तं यज्ञं बरोहसि प्रोक्षन्तो पुरुषं ज्ञानमग्रहः तेन देवा अयजन्त साध्याक्षये तस्मादिग्रन्थागं शिलिज्ञये तस्मात् यस्तु तस्मादजायत तस्मादस्वा अजायन्त येषो मया दतः गावोह यज्ञये तस्मात् तस्माद्जाता अजावयः यत्पुरुषं यदनुः कतिधा व्यदल्मयन् मुखज्ञस्य नो बाहुः काबूरुपादः उच्येते ब्राह्मणोऽस्य कासेत् बाहुरायन्यद्भुतः